ओम भवस्यदेवस्यवत्यनुभावं शर्वस्यदेवस्यवत्यनुभावं ईशानस्यदेवस्यवत्यनुभावं पशुपतिर्देवस्यवत्यनुभावं रुद्रस्यदेवस्यवत्यनुभावं उग्रस्यदेवस्यवत्यनुभावं भीमस्यदेवस्यवत्यनुभावं महादेवस्यवत्यनुभावं श्री महाकाली महालक्ष्मी महासरस्वती देवताभ्यो नमः त्रिशक्ति स्वरूपिणी श्रीचक्र यंत्राधिष्ठान देवताभ्यो नमो नमः यथाशक्ति पूजां समर्पयामि धूपम् वनस्पतिर्भवेर्दिविजयनानागन्धैः सर्वदेवानां धूपोऽयं प्रतिगृह्यतां महाकाली महालक्ष्मी महासरस्वती देवताभ्यो नमो नमः धूपमाघ्रापयामि एभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वजनमेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः उमामहेश्वर स्वामिने नमो नमः श्री महाकाली महालक्ष्मी महासरस्वती देवताभ्यो नमः श्रीचक्र यंत्राधिष्ठान देवताभ्यो नमः कर्पूर नीराजनं दृश्यामि नीराजनान्तरं पुष्पार्घ्यं समर्पयामि हर नमः पार्वती पतये हर हर महादेव हर ओम लक्ष्मीं क्षीरसमुद्रराजतनयां देव वनितां लोकैकदीपां गुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्र गंगाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वरां कुशोपाचभैर्मुद्रां करैर्वहं दीं कमलासनस्थां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके देवी नारायणे नमोस्तुते महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् यो वेदादौ स्वर प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीलस्य च परस्य महेश्वरः श्री महाकाली महालक्ष्मी महासरस्वत्यै नमो नमः वेदोक्त दिव्य सुवर्ण मंत्रपुष्पं समर्पयामि नमस्करोमि नमस्कारां समर्पयामि यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रदस्यन्ति प्रदक्षिणं पदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवः द्राहिमां कृपया देव शरणागतवत्सल अन्यथा शरणं नास्ति त्वमेव शरणं मम स्मात्कारुण्यभावेन रक्ष रक्ष महेश्वर रक्ष रक्ष महेश्वरी महाकाली महालक्ष्मी महासरस्वती देवताभ्यो नमः मनःपूर्वक प्रदक्षिण नमस्कारां समर्पयामि दक्षिणाय ते सर्वोपचार पूजां समर्पयामि स्वभौमा एतस्य राज्यमाहत्य यो राजासं ताद्यो भासो मे नैजते देवसुवामेतानि हवीगुंसि भवन्ति एतां तो वै देवानागं तवा त एवात्मै तवान् परेच्छन्ति तैर्मनस्सवन्ते राज्याय देवसो राजा भवति हिरण्यपात्रं मधोः पूर्णं ददाति पृथिव्यो सानीति एकधा ब्रह्मणोपहरति एकथैव यजमान आयुस्तेजोर्धाति देवदेवस्य अनन्तानन्तभोगोऽस्तु छत्रमाच्छादयामि चामरेण पीडयामि नृत्यं दर्शयामि गीतं श्रावयामि अश्वानारोहयामि गजानारोहयामि समस्तान्तोपचार राजोपचार शिक्षो यस्य स्पृच्छाद् रामोपचारः पूजा क्रियार्जोन्योनं सम्पूर्णदान्यात् सद्योपद्यरवच्चिरं मन्त्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वरी पूजनं मजादेव परिपूर्णं तदस्तुते अनया ध्यानवाहनादि पूजा भगवान् सर्वात्मकः देवी शरन्नवरात्र महोत्सवाङ्गत्वेन तृतीयदिवसे प्रदोषकाल पूजा समये एतत्फलं महाकाली महालक्ष्मी महासरस्वती देवतार्पणमस्तु सुप्रीता सुप्रजं नामरदा भवन्तु श्री महाकाली महालक्ष्मी महासरस्वती देवता पूजा प्रसादं शिरसा गृह्णामि सहस्रवर महादेवी शरमूलाशिताङ्कुरा सर्वगं हरतु मे पापं दूर्वादिस्वप्ननाशनी हरिः ओं स्वस्ति स्वस्ति श्रीदेवदेवोत्तम देवता सार्वभौम श्रीमदखिलाण्डकोटि ब्रह्माण्ड नायक वेद वेदांत वेद्या पुराण पुरुषोत्तम दिव्य मंगल विग्रह श्री महाकाली महालक्ष्मी महासरस्वती देवता प्रीत्यर्थम शरन्नवरात्र महोत्सवाङ्गत्वेन तृतीय दिवसे प्रदोषकाल पूजानन्तरं चतुर्वेद प्रिया चतुर्वेद पारायणमुधारया तेषां प्रथमतः अर्ग्वेद प्रिया अर्ग्वेद पारायणमुधारया ॐ रात्रे व्यक्षतायते पूरुत्रा देव्या अक्षभिः विश्वाधिष्ठयोधिता स्वस्ति अर्ग्वेद श्रवणानन्तरं यजुर्वेद पारायणमवधारया ॐ गायत्री त्रिष्टुप् पंक्त्या सह बृहच्चुष्णिः गकुत्सोचेभिः शिम्यं दत्त्वा द्विपदाया चतुष्पदा त्रिपदाया च षट्पदा सछन्दाया च विच्छन्दा शोचेभिः शिम्यं दत्त्वा महानां नीरेवतयो विश्वा आशा प्रचोदने मेघ्ना विद्युतो वाचः शोचेभिः शिम्यं दत्त्वा रजता हरिणे शेषायुजो युज्यन्ते कर्मभिः
అస్వస్య వాజినస్వజశోచేభిః శమ్యం దత్వా స్వస్తి యజుర్వేదశ్రవానంతరం సామవేదపారాయణముధారయ అగ్నాయాహివేతజే గృహాణో హవ్యదాతజే నిహోతా సత్స్య బలిషే స్వస్తి సామవేదశ్రవణానంతరం అథర్వణవేదపారాయణముధారయ షण्डो देवेरभिष्टयापो भवन्तु वेतये संयोरभिस्रावन्तु नः स्वस्ति चतुर्वेदश्रवणानन्तरम् उपनिषद्वाक्यप्रिया उपनिषद्वाक्यपारायणमवधारय आनन्दो ब्रह्मेति व्यजानात् आनन्दाध्येव खल्विमानि भूतानि जायन्ते आनन्देन जातानि जीवन्ति आनंदं प्रयन्त्यभिसंविशन्ति ते सैषा भार्गवे वारुणे विद्या परमे व्योमन् प्रतिष्ठिता सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ललिता गीतमुपधारय वागर्धाव संपृक्तौ वागर्ध प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ श्रीमाता श्रीमहाराज्ञे श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता आबालगोपविदिता सर्वानुल्लङ्घ्य शासना श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी श्रीशिवाशिवशक्त्यैक्यरूपिणे ललिताम्बिका एवं श्रीललितादेव्यां नाम्नां सहस्रकं जगुः स्वस्ति वाक्यमुधारय स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। यजमान समस्त भक्तजनानां बन्धुजनानां योगक्षेमस्थैर्य धैर्य विजय अभय आयुरारोग्य ऐश्वर्याभिवृद्धिरस्तु। श्री महाकाली महालक्ष्मी महासरस्वती देवता प्रसाद सिद्धिरस्तु।